व्यञ्जनम्। अनेकार्थस्य शब्दस्य वाचकत्वे नियन्त्रिते एकत्रार्थे अन्यथी हेतुः व्यञ्जना साविधाश्रय। बह्वर्थकशब्दप्रयोगे सति यदा संयोगादिभिः एकस्य अर्थस्य नियन्त्रणे जाते सति तद्भिन्नः अन्यः अर्थः यया वृत्त्या लभ्यते तत्र अभिधामूला व्यञ्जना भवति। तत्र लक्षणा न भवति, अभिधातः परं व्यङ्ग्यार्थः व्यञ्जनावृत्तिः अभिधामूला व्यञ्जना। तस्य उदाहरणम् एषः दर्शयति। एवं एकस्मिन् अर्थे अभिधया नियन्त्रिते या शब्दार्थस्य अन्यार्थबुद्धिहेतुः शक्ति, अन्यार्थ भिन्नार्थ बुद्धिहेतुः शक्तिः अभिधामूला व्यञ्जना भवति इति उक्तवान्। यथा मम तातपादानां महापात्र चतुर्दश भाषा विलासिनी भुजंग महाकवि महाकवीश्वर चंद्रशेखर सांख्य विग्रहिकाणा। अस्य तातपाद नाम पिता, दर्पणकारस्य पिता चंद्रशेखर सांख्य विग्रहिका। महापात्रः प्रधानमन्त्री अस्ति। चतुर्दश भाषा विलासिनी भुजंगः, एषः 18 भाषा वारविलासिनी भुजंगः इति उक्तवान्। एषः 14 भाषा विलासिनी भुजंगः। महापुरुषाः एव आसन् एते। महाकवीश्वर, कवीश्वरः अपि नास्ति, महाकवीश्वरः, महाकवीनामपि ईश्वरः। चंद्रशेखर सांख्य विग्रहिकाणां पद्यम्। दुर्गालंघित विग्रहो मनसिजं सम्मीलयं तेजसा प्रोद्यद्राजकलो गृहीत गरिमा विश्वग्वृतो भोगिभिः नक्षत्रेश कृतेक्षणो गिरिगुरौ गाढामृचिं धारयन् गामाक्रम्य विभूतिभूषिततनु राजत्युमा वल्लभः। भानुदेव नृपतेः आस्थाने प्रायः अयमासीत्। भानुदेवः इति कश्चन राजा, तस्य आस्थाने अयं पण्डितरूपेण प्रायः आसीत् अथवा मन्त्रिरूपेण। तस्य स्तुतिः अस्मिन् पद्ये विद्यते। भानुदेव नृपति स्तुतिः। एवमस्ति दुर्गालंघित विग्रहः। दुर्गः नाम पोर्ट, पोर्ट दुर्गः इत्युच्यते। दुर्गाः अपि 7 वर्तन्ते। अर्थशास्त्रे वर्ण्यते 7 दुर्गाः भवन्ति। वनदुर्गः, जलदुर्गः, एवं दुर्गाः 7 भवन्ति। सामान्यतः अस्माभिः एवं शिलाभिः निर्मितं पोर्ट भवति, तदेव दुर्गः इति प्रधानतया उच्यते। 7 भवन्ति दुर्गाः राष्ट्रे। दुर्गैः अलङ्घित विग्रहः। विग्रहः नाम युद्धम्। दुर्गाः अत्यन्तं सम्यक् सन्ति इति कारणात् अस्य विग्रहः अर्थात् युद्धम् अलङ्घितं भवति। दुर्गैः दुर्गकारणैः इत्यर्थः। कारणभूतैः दुर्गैः
हेतौ तृतीया इत्यप्यस्ति खलु। अलङ्घितः विग्रहः शत्रुभिः अनाक्रान्तः विग्रहः। तत्र दुर्गं भवति चेत् शत्रुजनाः आगत्य दुर्गस्य अन्तः प्रविश्य सैनिकान् मारयन्ति स्म पूर्वकाले। दुर्गः यदा सम्यक् भवति तदा ते एतस्य उल्लङ्घनं कृत्वा अन्तः प्रवेष्टुं न शक्नुवन्ति। तस्मात् तथा कथयति। दुर्गापि 7 सन्ति, इदानीं मया सम्यक् न स्मर्यते। वनदुर्गः, जलदुर्गः, 7 दुर्गाः सन्ति, अर्थशास्त्रे उच्यते। तादृशः अयम् उमावल्लभः। उमा नाम भानुदेवनृपतेः पत्नी, भार्या। उमावल्लभः भानुदेवनृपतिः। सः राजति, शोभते। भानुदेवनृपतिः कीदृशः इत्यत्र एवं वर्णयति। दुर्गालङ्घितविग्रहः, पुनः तेजसा मनसिजं सम्मीलयन्। तेजसा स्वकान्त्या मनसिजं मन्मथं सम्मीलयन्, आच्छादयन्, अर्थात् नीचैः कुर्वन्, अधः कुर्वन्। मन्मथः लोके सुन्दरः इति प्रसिद्धः। सुन्दरपुरुषेषु मन्मथः अग्रगण्यः भवति। तमपि एषः कान्त्या सम्मीलयति, आच्छादयति। अस्य कान्तिः मन्मथमपि आच्छादयति, यथा सूर्यस्य कान्तिः चन्द्रस्य कान्तिम् आच्छादयति। मन्मथस्यापि सौन्दर्यम् अस्य सौन्दर्यस्य पुरस्तात् मन्दं भवति, डल् भवति। तादृशः तेजसा स्वकान्त्या मनसिजं मन्मथं सम्मीलयन् प्रोद्यद्राजकलहः। प्रोद्यद्राजानः, प्रोद्यन्तः राजानः नाम उदयन्तः युवकाः नृपतयः। राज्ञां समूहः राजकम् इति उच्यते। प्रोद्यन्तः राजानः, प्रोद्यतां राज्ञां समूहः प्रोद्यद्राजकम् इति भवति। प्रोद्यद्राजकम् उदयन् नूतनराजगणः यः अस्ति अन्यत्र देशे, तान् सर्वान् अयं लाथ् आनयति अथवा लाति कट् करोति, छिनत्ति। आनीय कारागृहे वा स्थापयति अथवा लह इति लाति इति लह अथवा लुनाति इति लह इत्यपि स्वीक्रियते। लुनाति नाम छिनत्ति इत्यर्थः। लाति इति लह इति उच्यते, आनयति। प्रोद्यद्राजसमूहम् आनीय कारागृहे स्थापयति। अन्यथा ते किं कुर्युः? इदानीं पाकिस्तान् मध्ये अस्ति खलु, नवाज़ शरीफ इदानीं स्थाने अस्ति, किन्तु अन्यः कश्चन इम्रान् खान् सैनिकसमूहं स्वीकृत्य तत्र आक्रमणं कुर्वन् अस्ति। मह्यं स्थानं दीयताम् इति वार्तामध्ये अस्ति खलु। तथा भवति। युवकः राजः कश्चन उदयन् अस्ति चेत् तम् आनीय कारागृहे स्थापयति। गृहीत गरिमा, गरिमा नाम गौरवं महत्वं। गृहीतः गरिमा, गरिमा शब्दः पुल्लिङ्गे। गृहीतः गरिमा येन सह, येन गौरवं गृहीतमस्ति लोके, महत्वं सः। भोगिभिः विश्वग्भृतः, भोगिनः नाम सुखेच्छवः।
स्वच्छन्दरूपेण जीवनं कर्तुम् इच्छन्ति, सुखलालसाः भवन्ति, ते भोगिनः। भोगिभिः विश्वघूर्तः, विश्वक् नाम परितः, वृतः, आवृतः। सत्यं, कश्चन नायकः भवति चेत् तं परितः तस्य केचन आत्मीयाः आगच्छन्ति। ते किं कुर्वन्ति? तम् अवलम्ब्य सुखमनुभवन्ति। कश्चन MP भवति चेत् तस्य परिचयं स्वीकृत्य डेल्ली गच्छति। डेल्ली मध्ये तेषां किमपि फ्री भवति, तत् फेसिलिटी यद्यद् भवति तत्र एषः तिष्ठति। एवं कुर्वन्ति खलु। प्रतिभा पाटिल् तथैव कृतवती। अन्यान्यदेशं प्रति वृथा प्रवासं कृत्वा 200 कोटि रूप्यकाणि नाशितवती भारतस्य। 200 कोटि रूप्यकाणि। 1 crore 2 crore एवं न, 200। स्वयं किमपि कर्तुं न शक्नोति, स्वयं किमपि कर्तुं न शक्नोति। वृद्धा स्विमिङ्ग् कर्तुं न शक्नोति, किमपि कर्तुं न शक्नोति। सः हार्ट् फेल् भवति करोति चेत्। किन्तु तस्याः कुटुम्बबान्धवाः अन्ये ये सन्ति ते कृतवन्तः। फ्रान्स् गच्छति, जर्मन् वृथा एव। स्थानं प्राप्तमस्ति, सम्यक् अनुभोक्तव्यम्। अनुभोक्तुं सा न शक्नोति, यतोहि वृद्धा। किन्तु ताम् आश्रित्य अन्ये कुर्वन्ति। एवं वर्तते। भारतराष्ट्रपतिषु एव अत्यन्तं धनव्ययं कृतवती सा एव इति इदानीं भारतस्य हिस्टरी। बहु दुष्टा। राजा तथैव। राज्ञः तत्र पार्श्वे इतस्ततः भोगिनः तिष्ठन्ति। अथवा भोगिभिः विश्वघूर्तः अयम्। पुनः क्षत्रेश यः क्षत्रेश कृतेक्षणः न क्षत्रेश कृतेक्षणः इत्यस्ति। क्षत्रेशा नाम क्षत्रियवर्याः, क्षत्रियश्रेष्ठाः। तैः अयं कृतेक्षणः न भवति, कृतवीक्षणः न भवति। अर्थात् क्षत्रियवर्याः एनं द्रष्टुं न शक्नुवन्ति। तथा अयं तेजस्वी प्रतापशाली अस्ति। एषः तं पश्यति चेत् क्षत्रियश्रेष्ठाः अपि एवं कुर्वन्ति। मुखं द्रष्टुमेव न इच्छन्ति अथवा बिभ्यन्ति। तादृशः अयं क्षत्रेश कृतेक्षणः। क्षत्रैः अवलोकितः अयं नास्ति। क्षत्रियाः यस्य परिचयं सम्यक् न जानन्ति, यतोहि नैव पश्यन्ति। किञ्चिदेवं करोति, मास्तु इति चिन्तयति। कीदृशः स्यात्। पुनः गिरिगुरौ गाढां रुचिं धारयन्। गिरिगुरौ, गिरिगुरुः ईश्वरः। गिरीशः इत्युच्यते खलु, शिवः। गिरिगुरु, गिरिगुरौ शिवे। गाढां रुचिं धारयन्। अत्यंत रुचिं, गाढ़ा नाम डीप इत्यर्थः। गाढ़ां रुचिं धारयन्, अत्यंत आसक्तिं धारयन्। गाम आक्रम्य, गाम नाम भूमिं, गौः गावौ गावः गाम, गोशब्दस्य बहवः अर्थाः भूमि। अत्र भूमिम् आक्रम्य, समग्र भूमंडलम् आक्रम्य, कीर्तिदृष्ट्या प्रतापदृष्ट्या आक्रम्य।
विभूतिभूषिततनुः विभूतिः नाम सम्पत् सुवर्णहारः रत्नहारः केयूरः इत्यादयः ये सुवर्णाभरणसामग्र्यः सन्ति सुवर्णाभरणविशेषाः तैः अयं भूषितः विभूतिभूषिततनुः विभूतिभिः स्वर्णादिभिः भूषिता तनुः अलङ्कृता तनुः देहः यस्य सः विभूतिभूषिततनुः तत्र राजति इति रेफः अस्ति इति कारणात् तनु इति जातः दीर्घः भवति खलु तनु तनु इति शब्दाप्यस्ति तनु स्त्रियां मूर्तिस्तनुस्तनूः भूशब्दौ तनु इति शब्दः अर्थः तनु इत्येव देहः तथापि स्वीकर्तुं शक्यते तादृशः उमावल्लभः भानुदेव नृपतिः राजते शोभते दुर्गालङ्घितविग्रहः दृढैः दुर्गैः अनाक्रान्तशत्रुयुद्धः शत्रुभिः अस्य युद्धं न आक्रान्तमस्ति कदाचिदपि दुर्गाः अत्यन्तं दृढाः सन्ति अस्य पुनः तेजसा स्वकान्त्या मनसिजं मन्मथं सम्मीलयन् मन्मथम् अपि आच्छादयन् अधः कुर्वन् प्रोद्यद्राजकलः राजकलः उदयनृपतीनां कारागृहे बन्धनं कृतः प्रोद्यन्तः राजानः ये सन्ति तेषां समूहः प्रोद्यद्राजकम् इति भवति तथा एव यथा युवतीनां समूहः यौवतम् इत्यादि रूपं भवति तथैव रूपमस्ति राजकं लाति आनीय कारागृहे स्थापयति स्म राजकलः गृहीतगरिमा गरिमाणं महत्त्वं गौरवं बिभर्ति धारयति लोके गृहीतः गरिमा येन सह भोगिभिः सुखलालसैः जनैः विश्वपरितः आवृतः एषः गच्छति चेत् भोगिनः पार्श्वे गच्छति यत्र कुत्र आत्मीयाः परिचयबलात् गच्छति यः क्षत्रेशकृते क्षणः न क्षत्रियश्रेष्ठैः यः नावलोकितः गिरिगुरौ गाढां रुचिं धारयन् गिरिगुरुः शिवः गिरीशः इत्युच्यते गिरीशो मृडः अमरकोशे गिरीशः शिवः गिरिगुरुः शिवः तस्मिन् गाढां रुचिम् अत्यन्त आसक्तिं धारयन् गाम् आक्रम्य भूमण्डलम् आक्रम्य व्याप्य इत्यर्थः विभूतिभूषिततनुः सुवर्णाभरणादिभिः भूषितदेहः उमावल्लभः भानुदेव नृपतिः राजति उभयथाप्यस्ति राजते ईदृशे श्लोके श्रुते सति यः अत्यन्तं व्युत्पन्नः भवति परिपक्वबुद्धिः तस्य मनसि अन्यः अर्थः अपि स्फुरति परिपक्वबुद्धिः भवेत् कोश व्याकरणादिषु व्युत्पन्नः काव्याध्ययनशीलः यः भवति पटुः भवति तस्य मनसि अत्र अन्यः अपि अर्थः स्फुरति सामान्यानां न स्फुरति तेषां भिन्ना कथा किन्तु
परिष्कृतमनस्कानाम् अन्यः अर्थः स्फुरति। दुर्गालङ्घितविग्रहः, दुर्गया, दुर्गा इति शब्दः, इदानीं पूर्वं दुर्गा इति शब्दः, दुर्गैः अलङ्घितः विग्रहः यस्य सः इत्यादि। इदानीं दुर्गया लङ्घितः, दुर्गया पार्वत्या आक्रान्तः विग्रहः देहः यस्य सः। दुर्गालङ्घितविग्रहः शिवः, पार्वत्या आक्रान्तदेहः शिवः। तो हि शिवस्य अर्धविद्ये देहं पार्वती आक्रम्य स्थिता, अत एव अर्धनारीश्वरः इति उच्यते। पुनः तेजसा, स्वतेजसा एव मनसिजं मन्मथं सम्मीलयन् आच्छादयन् अर्थात् मारयन्, नेत्राग्निना एव मारितवान् खलु शिवः मन्मथं, मन्मथं शिवः तथा मारितवान्। प्रोद्यद्राजकलहः, राजशब्दः बहुर्थकः। राजा, राजन् शब्दः नृपतिः इत्यर्थे यथा अस्ति तथा चन्द्रः इत्यर्थे अपि अस्ति कोशे। प्रोद्यन् राजा चन्द्रः, उदयच्चन्द्रः यः अस्ति तस्य कला, कला नाम खण्डः, पीस्, यस्य सः। चन्द्रस्य कलाभागं शिवः धरति खलु। प्रोद्यद्राजस्य उदयच्चन्द्रस्य कला खण्डः यस्य सः, प्रोद्यद्राजकलः। गृहीतगरिमा, महत्त्वं गृहीतवान् अस्ति लोके, तदपि अस्ति शिवस्य। भोगिभिः सर्पैः, भोगिन् शब्दः सुखलालसः इत्यर्थे यथा भवति तथा भोगी सर्पः, सर्पस्य यत् फणामण्डलं भवति, फणाभागः, तस्य भोगः इति नाम। भोगः अस्य अस्ति इति भोगी। शिवस्य देहे पूर्णतया सर्पाः तिष्ठन्ति, विश्वग्वृतो भोगिभिः भासमाना भुजङ्गैः। रुद्राध्यायस्य ध्यानश्लोके अस्ति एतत्। भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाः एवमागच्छति। चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषाः प्रणतभयहराः शाम्भवाः मूर्तिभेदाः। सितरुचो भासमाना भुजङ्गैः, अत एव सः नागभूषणः इति उच्यते। सर्वत्र शिवस्य देहे सर्पत्र अत्र अत्र भोगिभिः वृतः। नक्षत्रेश कृतेक्षण, नक्षत्रेशः चन्द्रः, उडुपः इत्युच्यते। उडु नाम नक्षत्रं, तारापतिः इत्यपि चन्द्रः उच्यते। नक्षत्राणाम् अधिपः चन्द्रः, नक्षत्रेशः। तेन कृतम् ईक्षणं, तेन कृतम् ईक्षणं यस्य, चन्द्रेण यस्य ईक्षणम् अवलोकनं कृतं, वीक्षणं कृतं, सः नक्षत्रेश कृतेक्षणः। चन्द्रः उपरि अत्र स्थित्वा प्रतिक्षणं शिवं वीक्षमाण एव तिष्ठति। जटामण्डले तत्र चन्द्रः अस्ति, सः एनं पश्यन्नेव तिष्ठति। नक्षत्रेशेण कृतम् ईक्षणं यस्य,
चंद्रेण यस्य ईक्षणं कृतमस्ति सः नक्षत्रेश कृते क्षण। गिरिगुरौ, गिरिगुरुः कः? गिरीणां श्रेष्ठः हिमालय, गिरिश्रेष्ठः हिमालयः। तस्मिन् गाढां रुचिं धारयन् अत्यन्तासक्तिं कुर्वन्। हिमालये वर्तते शिवः, हिमालयवासी अस्ति सः। हिमप्रदेशे एव शिवः तिष्ठति। शिवस्य चित्रमपि भवन्तः कदाचित् पश्यन्तु, हिमप्रदेशे तिष्ठति। गाढां रुचिं धारयन्, गिरिगुरौ गाढां रुचिं धारयन्। गामाक्रम्य, गौः नाम वृषभः। गोशब्दः पुल्लिङ्गे स्त्रीलिङ्गे च समानः। वृषभम् आक्रम्य, नन्दी इति तस्य वाहनमस्ति, सः वृषभः। अत एव अयं वृषभध्वजः, वृषकेतनः, समाललम्बे वृषराजकेतनः। कुमारसम्भवे उच्यते समाललम्बे वृषराजकेतनः। नन्दिवाहनः भवति शिवः, सः वृषभः वर्तते। शिवमन्दिरस्य पुरस्तात् क्रियते खलु, नन्दी क्रियते, एवं तिष्ठति नन्दी। तम् आक्रम्य सः गच्छति यत्र कुत्र, नन्दी। सत्यं कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतकृष्ठम्। कैलासगौरं वृषमारुरुक्षोः, कैलासपर्वतवत् श्वेतवर्णयुक्तं वृषभम् आरोहति स्म शिवः। कालिदासेन वर्णयति कैलासगौरं वृषमारुरुक्षोः। विभूतिभूषिततनुः, विभूतिः नाम भस्म, भसित विभूति। शंकराचार्य संप्रदाये एवं क्रियते खलु, विभूति देहेऽपि। शिवः तथैव विभूतिभूषिततनुः अयम्। श्मशानस्य यत् भस्म भवति तत् लेपयति अङ्गेषु। विभूतिभूषितदेहः शिवः। उमावल्लभः, उमावल्लभः, उमाप्रियः, उमापतिः शिवः राजति। दुर्गालङ्घितविग्रहः, दुर्गया आक्रान्तदेहः। तेजसा मनसिजं सम्मीलयन्, स्वतेजसा नेत्राग्निना मन्मथं मारयन्। प्रोद्यद्राजकलहः, उदयचंद्र खंडयुक्तः, चंद्रस्य खंडः कला। गृहीत गरिमा, महत्वं गृह्णन् धारयन् लोके। भोगिभिः विश्ववृतः, सर्पैः परितः आवृतः। नक्षत्रेश कृते क्षणः, चंद्रेण प्रतिक्षणं वीक्ष्यमाणः। कैश्चिदुच्यते नक्षत्रेश कृते क्षणः इति अर्थः सम्यक् अस्ति चेत् भवन्तः स्वीकुर्वन्तु। नक्षत्रेशः चंद्रः अत्र तिष्ठति। तत्र शिवस्य
जटाबन्धनम् अत्र क्रियते, शिरसि क्रियते, तस्य अन्तः गर्तः अस्ति। जटाबन्धनं यत् तत्र कृतमस्ति एवं तत्र गर्तः अस्ति, तत्र गर्ते गङ्गा अस्ति। गङ्गा किं गङ्गा शिवस्य प्रियतमा भवति। शिवः साक्षात् इदानीं पार्वतीं त्यक्त्वा तया साकं व्यक्ततया सम्भाषणं कर्तुं न पारयति, पार्वती तर्जयति। तस्मात् चन्द्रं पृच्छति, किं कथयति, वदतु वदतु। चन्द्रः तत्रैव मीडियेट्, तस्मात् तमेव सर्वदा पश्यति। वार्ता अस्ति वा, कापि वार्ता अस्ति वा इति पृच्छति। तस्मात् नक्षत्रेषे चन्द्रे कृतं वीक्षणं येन सह, चन्द्रे एव सर्वदा एवं दृष्टिं प्रसारयति उपरि। चन्द्रः मीडियेटर्। एषः अर्थः सम्यक् अस्ति चेत् तमपि स्वीकर्तुमर्हति। नक्षत्रेश कृते क्षण गिरिगुरौ गिरिश्रेष्ठे हिमालये गाढां रुचिं धारयन् अत्यन्तासक्तिं कुर्वन् गामाक्रम्य वृषभं नन्दिनम् आक्रम्य आरुह्य इत्यर्थः। विभूतिभूषिततनुं भस्मभूषितदेहः उमावल्लभः शिवः राजति शोभते। इति द्वौ अर्थौ यः व्युत्पन्नः भवति तस्य मनसि एवम् अर्थस्फुरणं भवति। अर्थद्वयम्। अस्य विवरणं करोति दर्पणकारः। अत्र अभिधामूला व्यञ्जना अस्ति इति वदति। पश्यामः, अत्र प्रकरणेन अभिधेये उमावल्लभशब्दस्य उमा नाम महादेवी वल्लभ भानुदेव नृपतिरूपे अर्थे नियन्त्रिते व्यञ्जनया एव गौरीवल्लभरूपो अर्थः बोध्यते एवमन्यत्। किं जातं, चत्वारः चरणाः सन्ति श्लोके। एषः कथयति भानुदेवः अत्र वाच्यः। किमर्थं? नानार्थकशब्दप्रयोगः अत्र अस्ति श्लोके। नानार्थकशब्दप्रयोगे सति कः अर्थः ग्राह्यः इति संशयः अस्माकं। तदा प्रकरणं किं करोति? प्रकरणं राज्ञः वर्णनं चलति खलु, तस्मात् प्रकरणानुसारेण अत्र प्रधानतया प्रतिपाद्यः भानुदेव नृपतिः। तस्मात् अभिधा भानुदेव नृपति परे अर्थे नियन्त्रिता भवति। यथा अस्माभिः पूर्वं दृष्टं भीमार्जुनौ इत्यादिषु साहचर्यरूपेण अंशेन बह्वर्थकः अपि शब्दः सन्नपि सः एकस्मिन् अर्थे नियन्त्रितो भवति, कंट्रोल्ड् भवति, नियतो भवति। अन्ये अर्थाः तुष्णीं सैलेण्ट्। अन्यमर्थं तत्र वाच्यवृत्तिः न प्रतिपादयति, अभिधावृत्तिः न प्रतिपादयति। एवमेव अत्रापि बह्वर्थकशब्दप्रयोगः अस्ति इति कारणात् प्रकरणं किं करोति? अभिधाम् एकस्मिन् अर्थे एव कंट्रोल् करोति। अभिधा इत्थं गन्तुं प्रवर्तते, इत्थमपि गन्तुं प्रवर्तते।
इत्थं गच्छामि वा इति चिन्तयति तदा प्रकरणं किं करोति एवं गच्छति प्रकरणं तथा अस्ति तस्मात् भानुदेव नृपतिपरकमर्थम् अभिधा प्रतिपादयति अभिधा एकवारम् अर्थं प्रतिपाद्य विरता एव पुनः अर्थान्तरं न प्रतिपादयति एकवारम् अर्थं प्रतिपादितवती पुनः न पादयति किन्तु ये व्युत्पन्नाः सन्ति तेषां मनसि शिवपरकः अर्थः अपि मनसि स्फुरति दुर्गालङ्घितविग्रहः दुर्गया अनाक्रान्तविग्रहः देहः अर्धनारीश्वरः इत्यादि अर्थः स्फुरति तस्य अर्थस्य प्रतीतिः शिवपरकस्य अर्थस्य प्रतीतिः कथम् इति प्रश्नः अभिधया भवतु प्रकृतम् अर्थं प्रतिपाद्य विरता अभिधा प्रकृतः अर्थः कः भानुदेव नृपतिपरकः अर्थः प्रकृतः प्राकरणिकः तं प्रतिपाद्य विरता अस्ति अभिधा पुनः अर्थान्तरं न प्रतिपाद्यते द्वितीय अर्थः न स्फुरति मम भवान् मूर्खः पंडितान् उद्दिश्य उक्तम् अत्यन्तपण्डिताः ये प्राज्ञाः भवन्ति तेषां तथा भवतः स्फुरति वा द्वितीयः अर्थः पूर्वपक्षी कथयति मम न स्फुरति भवतः न स्फुरति चेत् मूर्खः भवादृशान् आश्रित्य कवयः काव्यं न कुर्वन्ति यः अत्यन्तं व्युत्पन्नः परिपक्व हृदयः तस्य तु चित्ते अर्थः स्फुरति शिवपरकः अर्थः अत्र सः कया वृत्त्या इति प्रश्नः भवति यदि अर्थः प्रतीयते तर्हि कापि वृत्तिः स्यात् लक्षणा भवतु मुख्यार्थबाधः न भवति गौणी भवतु गौणी लक्षणायामेव गतार्था इति पूर्वमस्माभिः प्रदर्शितमस्ति लक्षणायामेव अन्तर्भवति हेतोः समानत्वात् शिवपरकः अर्थः वाच्यः अस्तु प्राकरणिकम् एकम् अर्थं प्रतिपाद्य अभिधा पुनः अर्थान्तरं न प्रतिपादयति तर्हि अनन्यगतिकतया अपरः शिवपरकः यः अर्थः अस्ति श्लोके लभ्यमानः सः व्यञ्जनया इति मन्तव्यम् व्यञ्जनया लक्षणया मुख्यार्थबाधः न भवति कुत्र भवति भवतः ग्रामे कुत्रचित् शुनकः वा अथवा रासभः वा अस्ति चेत् दुर्गालङ्घितविग्रहो इत्यादि श्लोके शिवपरकः अर्थः लक्षणया प्रदीयते इति लिखतु लिखित्वा शुनकस्य पुरस्तात् स्थापयतु शुनकः तद् आघ्राति एकवारं किम् इति चेक् करोति झटिति वामिट् करोति दुर्गन्धभरितः सिद्धान्तः भवति भवतः कीदृशः सिद्धान्तः लक्षणः भवति अनन्यगतिकतया व्यञ्जनया एव शिवार्थप्रतीतिः इति स्वीकरणीयं भवति मार्गान्तरं नास्ति तथैव खलु आगतम्
अतएव अभिधामूला व्यंजन। बहुअर्थक शब्द प्रयोग स्थले एकस्मिन् अर्थे यदा अभिधा नियंत्रिता भवति तदा अन्यस्य अर्थस्य स्फूर्तिः यया वृत्त्या भवति सा अभिधामूला व्यंजना इति लक्षणकारिकायाम् उक्तवान्। बहुअर्थकशब्दप्रयोगः अस्ति भानुदेव नृपपरकरूपे एकस्मिन् अर्थे वाच्यवृत्तिः नियंत्रिता जाता प्रकरणवशात्, तथापि अस्माकं चित्ते शिवपरकः अर्थः स्फुरति। तत् कथम्? तदा व्यञ्जनां विना मार्गान्तरं न लभ्यते। तदेव वर्णयति अयम्। अत्र प्रकरणेन अभिधेयः अर्थः कः? प्रतिपाद्यः वक्तव्यः अभिधेयः। अभिधया वाच्यतया प्रतिपाद्यः अर्थः कः अस्ति? उमावल्लभशब्दस्य उमा नाम महादेवी वल्लभ भानुदेव नृपतिरूपः अर्थः। उमा नामक महादेवी, महादेवी नाम महाराज्ञी, देवी शब्दः राज्ञी क्वीन् इत्यस्मिन् अर्थे प्रयुज्यते संस्कृते। उमा नाम महादेवी, तस्याः वल्लभः प्रियः भानुदेव नृपति, भानुदेव नृपतिरूपः अर्थः अभिधेयः अत्र प्राकरणिकत्वात् प्रकृतत्वात्। यतोहि नृपस्य पुरस्तात् तस्य स्तुतिं कुर्वाणः अस्ति। नृपस्य स्तुतिः वक्तुः विवक्षिता अस्ति। तस्मिन् अर्थे भानुदेव नृपति रूपे अर्थे नियंत्रिते सति व्यंजनया एव गौरीवल्लभ रूपः अर्थः बोध्यते। गौरीवल्लभः शिवः, उमावल्लभः शिवः शोभते। गौरीवल्लभरूपार्थः प्रतीयते तदा प्रश्नः भवति कया वृत्त्या? यदि कश्चन अर्थः प्रतीयते तर्हि काचित् वृत्तिः स्यादेव। का वृत्तिः इति प्रश्नः। अभिधा भवतु इति चेत् न भवति अभिधा। यतोहि अभिधा प्रकृतं भानुदेव नृपतिरूपम् अर्थं प्रतिपाद्य विरता। नियंत्रिता भवति इति तु भर्तृहरिप्रवृत्तयस्तु उक्तवन्तः वैयाकरणवरिष्ठाः। बहुअर्थकशब्दप्रयोगे सति प्रकृततया यः प्रतिपाद्यः अर्थः अस्ति तस्मिन् अर्थे नियन्त्रणं भवति। तन्नयेन नियन्त्रणं जातं, भानुदेवनृपतिरूपः अर्थः लब्धः। किन्तु व्युत्पन्नानां चित्ते स्फुरन् यः शिवपरकः अर्थः अस्ति सः कया वृत्त्या? लक्षणया। लक्षणा न प्रवर्तते कारणाभावात्। मुख्यार्थबाधादि कारणत्रयं विद्यते, तदभावात् लक्षणा अत्र अर्थं न प्रतिपादयति। तर्हि गौणी इति चेत् गौणी अपि लक्षणायामेव गतार्था इति वयं प्रदर्शितवन्तः। अवशिष्टा एका एव वृत्तिः व्यञ्जनम्। विरता स्वभिधाद्यासु ययार्थो बोध्यते परः। अभिधा तात्पर्यं लक्षणा इत्यादयः वृत्तयः यदा विरमन्ति तदा अन्यः अर्थः यया बोध्यते सा व्यञ्जना इति लक्षणमुक्तवान्। तन्नयेन इदानीम् अत्र लक्षणा न भवति, व्यञ्जना स्वीकरणीया भवति, अभिधा अपि न भवति। अभिधामूला व्यञ्जना एवम् अन्यत्र अन्यत्रापि ऊह्यम् इत्यर्थः।
इतः परमस्ति लक्षणामूला व्यञ्जना। बहु सरलमस्ति। प्रयोजनवती लक्षणा अस्ति चेदेव व्यञ्जना भवति इति मया उक्तमासीत् पूर्वं। रूढिमूललक्षणायां व्यञ्जना न प्रसरति। प्रयोजनवती लक्षणा अस्ति चेदेव तत्र व्यञ्जना भवति। यतोहि तत्र फलरूपार्थः यः अस्ति सः न लक्ष्यः, सः व्यङ्ग्यः। तस्य प्रतिपादनार्थं तत्र किञ्चित् व्यञ्जना भवति। इदानीं लक्षणामूला व्यञ्जना चेत् तादृशम् उदाहरणं वक्तव्यं। कलिङ्गस्साहसिकः इत्युदाहरणं न भवति व्यङ्ग्यार्थस्य अभावात्। अत एव कारिकायां दर्शयति लक्षणोपास्यते यस्य कृते तत्तु प्रयोजनं यया प्रत्यायते सा स्याद् व्यञ्जना लक्षणाश्रया। यस्य कृते लक्षणा उपास्यते तत्तु प्रयोजनम्। यमर्थम् उद्दिश्य वक्ता लक्षणां स्वीकरोति, लक्षणाम् उपास्ते, सेवते, स्वीकरोति। यमर्थं मनसा कल्पयित्वा लक्षणां सः स्वीकरोति वाक्ये, सः अर्थः प्रयोजनरूपी अर्थः। यथा शीतत्वपावनत्वादय धर्माः ग्रामे प्रतिपादनीयाः इति चिन्तयति, तर्हि सः अर्थः प्रयोजनं। तस्य अर्थस्य सम्यक् ज्ञापनार्थं लक्षणात्मकवाक्यभङ्गी स्वीक्रियते वक्त्रा। तस्मात् यस्य कृते लक्षणा उपास्यते, लक्षणा स्वीक्रियते तदेव प्रयोजनम्। तथैव खलु अग्निर्माणवकः, माणवके तेजस्वित्वं प्रतिपाद्यमस्ति, तत्पूर्वं स्फूर्तमस्ति वक्तुः चित्ते। ओ कथं प्रतिपादयामि? ओ तर्हि अग्निर्माणवकः, बालकः तेजस्वी इति कथयति चेत् वाच्यवृत्त्या एव प्रतिपादितः भवति अर्थः। तेन हृदयङ्गमता न भवति। प्रयोजनरूपार्थः अत्यन्तं प्रधानतया प्रतिपाद्य यदा व्यङ्ग्यतया तिष्ठति तदा तत्र हृद्यत्वम् उत्पद्यते। एवं प्रयोजनकारणादेव लक्षणा उपास्यते, स्वीक्रियते। तत्प्रयोजनं यया प्रत्याय्यते, प्रयोजनो रूपः अर्थः यया प्रतिपाद्यते सा लक्षणाश्रया व्यञ्जना, लक्षणामूला व्यञ्जना। उदाहरणं गङ्गायां घोषः। गङ्गायां घोषः इत्यत्र गङ्गातीरे घोषः इति लक्ष्यार्थः स्वीकृतः अस्ति। ततः परं शीतत्वपावनत्वादयो धर्माः अभिव्यज्यन्ते। शीतत्वपावनत्वादयः धर्माः न लक्ष्याः। ते व्यङ्ग्याः भवन्ति। प्रयोजनरूपार्थः अपि स एव अर्थः। शीतत्वपावनत्वादिरूपमर्थं प्रतिपादयितुमेव, ग्रामे प्रतिपादयितुमेव सः गङ्गायां घोषः इति लक्षणास्वीकारपूर्वकं प्रतिपादितवान्। लक्षणास्वीकारस्य हेतुः स्वघोषे शीतत्वपावनत्वादि प्रतिपादनं। भवतः ग्रामः कीदृशः इति प्रश्नं पृष्टवान्। ईदृशः ग्रामः इति वक्तव्यम्। तर्हि तत्र गङ्गायाम् अस्ति इत्यत्र एव पूर्णतया तत्र विरामः न भवति वाक्यस्य। गङ्गायाम् अस्ति इति वाक्यविन्यासेन अस्माकं ग्रामः गङ्गावत् शीतत्वपावनत्वादियुक्तः।
तादृश अर्थप्रतिपादनाय लक्षणा स्वीकृता तदेव यस्य कृते लक्षण उपास्यते तदेव प्रयोजनं तत् प्रयोजनं यया प्रत्यायते यया प्रतिपाद्यते सा लक्षणामूला व्यञ्जना गंगायां घोषः गंगा प्रवाहे घोषः अस्ति इति मुख्यार्थः लभ्यते स च बाध्यते गंगा तीरे घोषः इति लक्ष्यार्थः स्वीकृतः इतः परं शीतत्वपावनत्वादयत् वो गंगायाः तीरे बहु कूल भवति वायुः बहु सम्यक् भवति पवित्रः अपि अस्ति ग्रामः इति परं स्फुरति व्यङ्ग्यार्थः वस्तुतः अन्ते स्फूर्तः यः अर्थः अस्ति तमर्थं मनसा स्वीकृत्य एव वक्ता शब्दं प्रयुक्तवान् सः अर्थः वस्तुतः प्रतिपाद्य सः अर्थः व्यञ्जनया लभ्यते लक्षणायाः कार्यं यदा पूर्णतया सम्पन्नं गंगातीरे घोषः इत्याकारकः अर्थः लक्षणे यदा पूर्णतया लब्धः ततः परं शीतत्वपावनत्वादि अर्थानां स्फुरणं भवति अभिव्यञ्जनं भवति तस्मात् लक्षणामूला व्यञ्जना लक्षणामूला तदेव तेन उक्तं गंगायां घोषः इत्यादौ जलमयाद्यर्थबोधनादभिधायां तटाद्यर्थबोधनाच्च लक्षणायां विरतायां जलमयादि अर्थं प्रतिपाद्य अभिधा विरता तटाद्यर्थबोधनेन लक्षणा विरता गंगातीरे घोषः जलप्रवाहे घोषः इत्या अर्थं प्रतिपाद्य अभिधा विरता तीरे घोषः इत्याकारकमर्थं प्रतिपाद्य लक्षणा विरता तदा यया वृत्त्या शीतत्वपावनत्वादि अतिशयादिः बोध्यते सा लक्षणामूला व्यञ्जना स्पष्टमुक्तम्